परिविहाय तदुन्नतमुन्नतं परिमथन् पदपं करुहाचिरं व्यहरथाः करतालमनोहरं त्वदव गलितशोणितशोणितपाथसि गलितशोणितशोणित पाथसि फणिपतावसीदति सन्नतास्तद माधव पादयोः पुरैव चिराय परिश्रुत त्वदनुभावविलीन हृदोहिताःप्यनवाप्यपथैस्तवैर्नुनुवुरीश भवन्तमयं त्रितं फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितस्त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपूर्न करोति विरोधिताम् इति भवद्वचनान् फणिपतिर्निरगादुरगैः समं फणिवधूजन ज्वलितः रदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगथाः स्वजनैर्दिवसावधौ निशि पुनस्तमसाव्रज मन्दिरं व्रजितुमक्षमये जनोत्तरे समं ततः प्रबुधिता नथ पालय पालयेत्युदयदार्तरवान् पशुपालकान् अवितुमाशु महानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णतये हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो ಹರ ಹರೇ ದುರಿತೈ ಸಹ ಮೇ ಗದಾನ್ ಶ್ರೀಕೃಷ್ಣು ಕಾಳೀನು ಅನುಗ್ರಹಿಸೋವಿಂದ ಸಮಾಪ್ತಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಪ್ರಲಂಬಾಸುರ ಗೋವಿಂದಶಕಮು ಪ್ರಲಂಭಾ ದಿನೇ ಕಾಮದ भगवन् भवान गतो भवान् विपिनम् सूनिभिरपि गोपानां धेनुभिरभि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरैः सह बालैर्भाण्डीरकमागतो वटं क्रीडन् तावत् तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यः प्रलम्ब नाम भवन्तमापेदे जानन् अप्यभिजानन्निव तेन समं निबद्ध सौहार्दः पटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्घं बलभद्रकं भवत् कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामन श्रीदामानमधत् पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितः प्रलम्बो जहार तं दूरतो भवद्भीत्या त्वद्दूरं गमयं तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागाद्यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दूरतो रामः विगतभयो दृढमुष्ट्या भृसदुष्टं सपदि हत्वा दानववीरं प्राप्तं बलमालिलिङ्गिता प्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलं बरुचे हरे हरे क्लेशान् ప్రలంబాసురవధాను యాభై ఏడవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద ఎనిమిదవ దశకము దావానలము నుండి గోవులను గోపాలకులను సంరక్షించుట త్వయి విహరణలోలే బాలజాలై प्रलम्ब प्रमथन सविलम्बे धेनवः स्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषीकाख्यमीषां बभूवुः अनधिगतनिदाघक्रौर्यबृन्दावनान्ताद् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरह विषण्णा ऊष्मलग्रीष्मताप प्रसर विसरदम्भस्याकुलास्तम्भमापुः तदनुसहसहायैर्दूरमन्विष्य सौरे गलितसरणि सञ्जातखेदम् पशुकुलमभिवीक्ष्य त्वयि गतवति हि सर्वतोग्निर्जजृम्भे सकलहरिति दीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्ग अर्धदग्धाय वार्ताः अहः भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृसमिति तव वाचा मीलिताक्षेषु तेषु क्वनुदवदहनोऽसौ कुत्र मुञ्जाटवी सा सपदि ववृतिरेते हन्तभाण्डीरदेशे जय जय तव माया केयमीसेति तेषाम् नुतिभिरुदितः सो बद्ध नानाविलासः पुनरपि विपिनां ते प्राचरः पाटलादिप्रसवनिकरमात्रग्राह्य घर्मानुभावे त्वयि विमुखमिवोच्चैस्तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्छोषयन्तं तव भुजवदुदं च भूरि तेजःप्रवाहं तपसमयमनैशीर्यामुनेषु स्थलेषु तदनुजलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः सिखिकुलनवके काकाकुभि स्तोत्रकारी स्फुटकुटजकदम्ब स्तोमपुष्पाञ्जलिं च प्रविदधदनुभेजे देवगोवर्धनो अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपुरान् मानयन् కాననేషు తృణమమలవనాంతే చారు సంచారయంగా పవన పురపతే దేహి మే దేహ సౌఖ్యం దావానలము నుండి గోవులను గోపాలకులను రక్షించుటాను ఏబది ఎనిమిదవ దశకం సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద

त्वद्विलोकनरतास्ततस्ततः गोपिकास्तव न सेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयस्त्वद् गते न मनसा मृगे क्षणाः वेणुनादमुपकर्ण्य दूरतस्त्वद्विलासकथयाभिरे काननां तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणधुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च प्रभो तावकं यजनि वेणुरन्ध्रतरलाङ्गुलीदशं दलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनिः खेचरीः खगमृगान् पशूनपि च ताः धन्यधन्यमिति नन्वमानयन् आपि मधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतोबत कृतं त्याकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरिद्धमङ्गनाश्चित्तयो निजनितात् धनुग्रहात् बद्धरागविवसास्त्वयि प्रभो नित्यमा पुरिहकृत्य मूढतां रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यत्नतः स्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीद् भाग्यं भाग्यं पाहि मां मारुते వేణుగానము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ లక్ష్మీ నారాయణ గోవింద చేతసోన్వహం దశము గోపికారచేతామ్య यमुना तटसीम्नि सैकतीं तरलाक्षो गिरिजां समार्चिषन् तव नाम कथा समं सुदृशः प्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रतास्तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलो नदीतटं समयासीत समयासीत् तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपया नमिता वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वः सुदृशो यथायथम् इति नर्ममृदुस्मिते त्वयि ब्रुवति व्यामुहे वधूजनैः अयि जीवचिरं किशोर नस्तवदासीरवसीकरोषि किम् प्रदिशाम्बरमम्बुजे क्षणेत्युदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्षताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदा मुदा विदितं ननुवो मनीषितम् वदितारस्त्विह योग्यमुत्तरं यमुना पुलिने सचन्द्रिकाः क्षणदायित्यबलास्त्वमुचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगी प्रणयादयि वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवीर्विपिनां तेषु पुरेव वसञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामया वळिं कात्यायिनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवी पतिमे कुरुते नमः नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಗೋಪಿಕಾ ಅನು ಅರವದೆಯವ ದಶಕ ಸಮ ಹರಿ ಓಂ